नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। भारतस्य स्थायी सदस्यतायाः आग्रहः सुदृढः अभवत्। संयुक्त राष्ट्र सुरक्षा परिषदः स्थायी सदस्यतां प्राप्तुं निरन्तरं प्रयतमानं भारतम् अधुना अस्मिन् क्षेत्रे अधिकं समर्थनं प्राप्तवान्। टेस्ला संघस्य मुख्य कार्यकारी एलोन् मस्कः कतिपयेभ्यः मासेभ्यः पूर्वं संयुक्त राष्ट्रसङ्घस्य स्थायी सदस्यतायै भारतस्य तर्कं कृतवान्। सः दृढतया अवदत् यत् भारतेन संयुक्त राष्ट्रसङ्घस्य स्थायी सदस्यता प्राप्तव्या इति। अद्य समीपस्थयोः राज्ययोः मतदानम्। अद्य प्रथमचरणस्य मतदानस्य आरब्धं भवति। ओडिशानगरस्य समीपस्थौ छत्तीसगढ़ पश्चिमबङ्ग राज्ययोः निर्वाचनम् अद्य भवति। मतदानं प्रातः 8:00 सायं 5:00 भविष्यति। नियमव्यवस्थायाः सुरक्षायै सीमासुरक्षा दृढतरा अस्ति। अमित शाह विशाल मार्गशोभायात्रा कृतवान्। अहमदाबाद नगरे केन्द्रीय गृहमन्त्री अमित शाह भव्य मार्गशोभायात्रा कृतवान्। सः गान्धीनगरे मार्गशोभायात्रा आयोजयित्वा सामान्यसभायाः सम्बोधनम् अपि कृतवान्। अद्य अमित शाह गान्धीनगरतः नामाङ्कनं पञ्जीकरणं करिष्यति। नामाङ्कनात् पूर्वं सः विशालसभायां गत्वा समर्थकान् मिलितवान्। एप्रिल् 29 दिनाङ्के वित्तकोषाः अवकाशः भवन्ति। एप्रिल् मासस्य 29 दिनाङ्के देशे प्रथमचरणस्य निर्वाचनं भविष्यति। 21 राज्येषु केन्द्रशासितक्षेत्रेषु च 2,100 आसनेषु प्रायः 25,1600 अभ्यर्थिनां परीक्षणं भविष्यति। परन्तु मतदानदिने वित्तकोषः अवकाशः घोषितः अस्ति। यत्र मतदानं भविष्यति तत्र सर्वेषु नगरेषु राष्ट्रियवित्तकोषाः अवकाशः एव भविष्यन्ति। विद्यालये नारङ्गवर्णीय वस्त्रधारणेन विवादः अभवत्। तेलङ्गानाराज्यस्य मञ्चेरियल् मण्डलस्य एकस्मिन् विद्यालये धार्मिकवेषस्य विषये विवादः उत्पन्नः अस्ति। विद्यालयस्य प्राचार्यः अपि ताडितः भवति। नारङ्गवस्त्रं धारयित्वा विद्यालयपरिसरम् आगतानां केषाञ्चन छात्राणां विषये शिक्षकेन प्रश्नः कृतः। ततः परं विवादः उत्पन्नः। धार्मिकवस्त्रधारिणः विद्यालयपरिसरं किमर्थम् आगतः इति प्रश्नं कृत्वा शिक्षकः छात्राणां सम्मुखी भवति स्म। प्रतिशोधार्थम् अग्निना ज्वलति नेतन्याहु। मध्यपूर्वे अन्यत् भयङ्करं युद्धं बेञ्जामिन् नेतन्याहु प्रतिशोधार्थम् अग्निना प्रज्वलितः अस्ति। इरान् देशस्य आक्रमणस्य प्रतिशोधम् इस्रायेल् देशः करिष्यति। प्रधानमन्त्रिणा ओबामा मन्त्रिमण्डलम् अन्तिमनिर्णयं कर्तुम् आहूतवान्। इस्रायेल् देशः इरान् विरुद्धं युद्धं शीघ्रमेव घोषयितुं शक्नोति इति चर्चाः सन्ति। यूक्रेन् देशः पुनः लक्षितः अस्ति। देशस्य 17 नागरिकाः मृताः। विभिन्नदेशानां मध्ये युद्धं प्रचलति। कतिपय दिनानि मौनस्य अनन्तरं रूस् देशः पुनः आक्रमकरूपं दर्शितवान् अस्ति। यूक्रेन् देशः एकेन प्रबलेन क्षेपणास्त्रेण आहतः अस्ति। युद्धाय सज्जः अस्ति। यूक्रेन् देशस्य चर्निहिव् नगरं लक्ष्यं कृत्वा रूस् देशेन 3 क्षेपणास्त्राणि पातितानि सन्ति। अस्मिन् आक्रमणे यूक्रेन् देशस्य 17 नागरिकाः प्राणं त्यक्तवन्तः। रोहित शर्मा T20 विश्वकप चयनवार्तानां खण्डनं कृतवान्। भारतीय क्रिकेट दलस्य अधिनायकः रोहित शर्मा गणमाध्यम सञ्चारमाध्यमानां समाचारान् नाङ्गीकृतवान्। 2020 विश्वकप चयनसम्बन्धं चयनसमितेः अध्यक्षेन अजित अगरकरेण मुख्यप्रशिक्षकेन राहुल द्राविडेन च सह विशेषचर्चा कृता इति विषयं न स्वीकृतवान्। 2020 विश्वकप अमेरिका वेस्ट इण्डीज देशयोः जून् मासस्य प्रथमदिनात् आरम्भः भविष्यति इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।